स्मृतिः प्रत्यक्षमैतिह्यम् स्मृतिः प्रत्यक्षमैतिह्यम् स्मृतिः प्रत्यक्षमैतिह्यम् स्मृतिः प्रत्यक्षमैतिह्यम् स्मृतिः प्रत्यक्षमैतिह्यम् अनुमानश्चतुष्टयम् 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 एतैरादित्यमण्डलम् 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 सर्वैरेव विधा आस्त्यते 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 सूर्यो मरीचिमादत्ते सूर्यो मरीचिमादत्ते सूर्यो मरीचिमादत्ते सूर्यो मरीचिमादत्ते सूर्यो मरीचिमादत्ते सर्वस्माद्भुवनादधि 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 तस्याः पाकविशेषेण तस्याः पाकविशेषेण तस्याः पाकविशेषेण तस्याः पाकविशेषेण तस्याः पाकविशेषेण स्मृतं कालविशेषणं स्मृतं कालविशेषणं स्मृतं कालविशेषणं स्मृतं कालविशेषणं स्मृतं कालविशेषणं नदीभप्रभवात् काचित् नदीभप्रभवात् काचित् नदीभप्रभवात् काचित् नदीभप्रभवात् काचित् नदीभप्रभवात् काचित् अक्षय्यात्स्यन्धते यथा अक्षय्यात्स्यन्धते यथा अक्षय्यात्स्यन्धते यथा अक्षय्यात्स्यन्धते यथा अक्षय्यात्स्यन्धते यथा